ஸ்ரீமத் பாகவதம் மூன்றாவது ஸ்கந்தம் 20வது அத்தியாயம். அத விம்சோऽध्यायः. शौनक उवाच महिं प्रतिष्ठा मध्यस्य सौते स्वायम्भुवो मनुः कान्यन्वतिष्ठद्वाराणि मार्गायावरजन्मनाम्. क्षता महाभागवत कृष्णस्यैकान्तिकः सुहृतो यस्तद्याजाग्रजं कृष्णे सापत्यमघवानिति. द्वैपायनादनवरो महित्वेतस्य देहजः सर्वात्मनाश्रितः कृष्णं तत्परां शाप्यनुवृतः. किमन्वपृच्छन् मैत्रेयं विरजास्तीर्थसेवया उपगम्य कुशावर्त आसीनं तत्त्ववित्तमम्. तयोः संवदतो सूत प्रवृत्ता ह्यमलागताः आभोगाङ्गा इव गग्निर्हरे पदाम्बुजाश्रयाः. तान कीर्तय भद्रं ते कीर्तन्योद्धारकर्मणः रसज्ञगो नो तृप्येत हरिलीलामृतं बिभन्. एवमुग्रश्रवा पृष्ट ऋषिभिर्नैमिषायणैः भगवत्यर्पिताद्यात्मस्थानाः श्रूयतामिति. सुत उवाच हरे दृढक्रोडतनो स्वमायया निशम्य घोरुद्धरणं रसातलात् लीलां हिरण्याक्षम् अज्ञाय हतं सञ्जातहर्षो मुनिमाह भारतः. विदुर उवाच प्रजापतिपतिसृष्ट्वा प्रजासर्गे प्रजापतीन् किमारभत मे ब्रह्मन् प्रबृह अव्यक्तमार्गवितो. ये मरीच्यादयो विप्रा यस्तु स्वायम्भुवो मनुः ते वै ब्रह्मण आदेशात् कथमेतत् अभावयन्. सद्वितीया किमसृजन् स्वतन्त्रावुत कर्मसु आवोस्वित्संहता सर्व इदं स्म समकल्पयन्. मैत्रेय उवाच दैवेन दुर्वितर्क्येन परेणानिमिषेण च जातशोभात् भगवतो महानासीत् गुणत्रयात्. रजप्रधानान् महतस्त्रिलिङ्गो दैवसोदिदात् जातससर्च भूतादि वियदादीनि पञ्चशः. तानि चैकैकशस्रष्टम स्मर्थानि बौद्धिकं संहत्य दैवयोगेन हैममण्डमवासृजन्. शोषयिष्ठाब्धिसलिले आण्डकोशो निरात्मकः साग्रं वैवर्षसाहस्रमन्ववात्सीत्थमीश्वरः. तस्य नाभेरभूद्भस्मं सहस्रार्कोरुदीदिति सर्वजीवनिकायौको यत्र स्वयम् अभूत्स्वराट्. सेनुविष्टो भगवता यश्चेते सलिलाशये लोकसंस्थां यथा पूर्वं निर्ममे संस्थया स्वया. ससज्जच्छायया विद्यां पञ्चपर्वाणमग्रतः तामिश्रमन्दतामिश्रं तमोमोहो महातमः. विससज्जात्मनकायं नाभिनन्दं स्तमोमयं जगृहुर्यक्षरक्षांसि रात्रिं क्षुद्रुत्समुद्भवाम्. क्षुद्रुभ्याम् उपसृष्टास्ते तं जग्धुम् अभिदुद्रुवुः
मा रक्षतैनं जक्षत्वमित्यूषु क्षुत्रुदर्दिताः देवस्तानागसंविघ्नो मां जक्षत रक्षत अहो मे यक्ष रक्षांसि प्रजायूयं बभूविथ देवता प्रभया या दिव्यन् प्रमुखतो सृजत् ते आहर्षु देवयन्तो विसृष्टां तां प्रभामहः देवो देवां जगन्नत सृजति स्माति लोलुपान् तयेनं लोलुपतया मैथुनायाभिभेदिरे ततो हसन् स भगवान् असुरैर्निरपत्रपैः अन्वीयमानस्तरसा क्रुद्धो भीतपरापतत् स उपव्रजय वरदं प्रपन्नार्तिहरं हरिम् अनुग्रहाय भक्तानाम् अनुरूपात्मदर्शनम् पाहि मां परमात्मंस्ते प्रेषेणेनासृजं प्रजाः तायि मायबितुं पापा उपाक्रामन्ति मां प्रभो त्वमेक किल लोकानां क्लिष्टानां क्लेशनाशनः त्वमेक क्लेशदस्तेषाम् अनाशन्नपतां तव सो अवधार्यास्य कार्पण्यं विविधात्मदर्शनः विमुञ्चात्मतनुं घोरम् इत्युक्तो विमुमोचः त्वां क्वनचरणाम्बोजां मदविह्वललोचनां काञ्चीकलापविलसद्दुकूलच्छन्नरोदसम् अन्योन्यश्लेषयोतुङ्गनिरन्तरपयोधरां सुनासां सुद्विजां स्निग्धहासलीलावलोकनाम् गुहन्तीं व्रीडया आत्मानं नीलीलाकवरूदिनीम् उपलभ्यासुरा धर्म सर्वे सम्मुमुहुः स्त्रियम् अहो रूपमहो धैर्यम् अहो अस्या नवं वयः मध्ये कामयमानानाम् अकामेव विसर्पति वितर्कयन्तो बहुधा तां सन्ध्यां प्रमदाकृतिम् अभिसम्भाव्य विश्रम्भात् पर्यपृच्छन् कुमेदशः कासी कस्यासि रम्भोरु को वार्तस्तेऽत्र भामिनी रूपद्रविणपण्येन दुर्भगान्नो विबाधसे यावा काचित्त्वम् अबले तिष्ट्या सन्दर्शनं तव उत्सुनोषि क्षमानानां कन्दुकक्रीडया मनः नैकत्र ते जयति शालिनी पादपद्मं घ्नन्त्यामुः करतलेन पतत्पदङ्गम् मद्यं विषिदति बृहत्स्तनाभारपीतं शान्तेव दृष्टिरमला शुशिकासमूहः इति सायन्तनीं सन्ध्याम् असुरा प्रमदायतीं प्रलोभयन्तीं जगृहुर्मत्वा मूढधियस्त्रियम् प्रहस्य भावगम्भीरं जिक्रन्ति आत्मना कान्त्या ससर्ज भगवान् गन्धर्वा अप्सरसां गणान् विससर्ज तनुं तां वै ज्योत्स्नां कान्तिमतीं प्रियां तयेव चाददु प्रीत्या विश्वावसु पुरोगमाः सृष्ट्वा भूतपिशाचांश भगवानात्मदन्द्रिणा दिग्वाससो मुक्तकेशान् वीक्ष्य चामीलयदृशो जगृहुस्तद्विसृष्टां तां जृम्भणाढ्यां तनुं प्रभोः
नेत्रामिन्द्रियविक्लेथो यया भूतेषु दृश्यते येनोचिस्तान् दर्शयन्ति तमुन्मादं प्रचक्षते ऊर्जस्वन्तं मन्यमान आत्मानं भगवानजः साध्यान् गणान् पितृगणान् परोक्षेण सृजत् प्रभुः त आत्मसर्गं तं कायं पितरः प्रतिपेदिरे साध्येभ्यश्च पितृभ्यश्च कवयो यद्वितन्वते सिद्धान् विद्याधरां शैव तिरोधानेन सोऽसृजत् तेभ्यो ददात्तमात्मानम् अन्तर्धानाख्यम् अद्भुतम् स किन्नरान् किं पुरुषान् प्रत्यात्म्येनासृजत् प्रभुः मानयन्नात्मनात्मानम् आत्माभासं विलोकयन् ते तु तज्जगृहुरूपं त्यक्तं यत्परमेष्टिना मिथुनीभूय गायन्तस्तमेवोत्सशिकर्मभिः देहेन वै भोगवता शयानो बहुचिन्तया सर्गेणोपजिते क्रोधातुत् ससर्जः तद्वपुः ये हि यन्तामुत केशा आहयस्तेऽङ्गजञ्जिरे सर्पा प्रसर्पत क्रूरा नागा भोगोरुकन्धराः स आत्मानं मन्यमान कृतकृत्यमिवात्मभुः तदा मनुं ससर्जान्ते मनसा लोकभावनान् तेभ्यसोऽत्यसृजत् स्वीयं पुरं पुरुषमात्मवान् तान् दृष्ट्वा ये पुरा सृष्टा प्रशशंसु प्रजापतिम् अहो एतज्जगत्सृष्टः सुकृतं वदते कृतं प्रतिष्ठिता क्रिया यस्मिन् साकमन्नमदामहे तपसा विद्यया युक्तो योगेन सुसमाधिना ऋषीन् ऋषिर्हृषिकेश ससज्जाभिमता प्रजाः तेभ्यश्चैकैकशस्वय देहस्यां शमाधादजः यत्तत्समाधियोगर्दिदि तपो विद्या विरक्तिमतो एते श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे 20ोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द सद्गुरुनाथ महाराज की जय।